हरि ओम भूभिर्भोक्ताच्चोरुवरिणान्तरिक्षं महित्वा उपस्थे देवीरिधेक्यमन्नाथमन्नात्याजादधे आयङ्गुः पृष्टिरक्तमीरसनन्मातरं पुनः पितरं च प्रजं सुवः त्रिपुंसत्था भविरादिदिपाक्पतङ्गादिशिस्तये प्रत्यस्तवहच्युभिः अस्य प्राणादपारत्यन्तश्चरतिरोचना व्यक्षन्महिषस्सुवः यत्वा क्रुद्धः पुरोपमन्युना इरवर्त्या सुकल्पमग्ने तत्त्वपुनस्तोद्दीपयावसि यत्ते मञ्जुपरोक्तस्य पृथिवीमनदध्वसे आदित्या विश्वे तद्देवा असवस्त समाभरन् मनोज्योतिर्जतापाद्यं विच्छन्नं यज्ञकुंसभिमन्दधातु बृहस्पतिस्तनताभिमन्नो विश्वे देवा इह मारयन्ताम् सप्तते अग्ने समिधः सप्त ऋक्वाः सप्त ऋषयः सप्तधापप्रियाणि सप्तहोत्राः सप्तधात्वा हिदन्ति सप्तयोनीरा पुनस्ताघृतेन पुनरूर्जानुवर्तस्य पुनरग्न इशाजुषा पुनर्नः पाहि विश्वतः सहरय्यानुवर्तस्वाग्ने पिन्वस्वधारया विश्वप्स्नुया विश्वरस्परि लेकस्य लेकस्सुलेकस्तेन आदित्या आज्यञ्जुषाणाभियन्तु केतस्य केतस्तेन आदित्या आज्यञ्जुषाणाभियन्तु विवस्वाकम् अरितिर्देवज्योतिस्तेन आदित्या आज्यञ्जुषाणाभियन्तु महीद्यौः पृथिवी च न इमं यज्ञं ममिक्षताम् विपृतां नो भरीमभिः। ॐ शान्तिः शान्तिः शान्तिः।